भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासनं सन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्मयवपुर्धृतशङ्खचक्रः। ॐ मित्राय नमः, ॐ रवये नमः, ॐ सूर्याय नमः, ॐ भास्कराय नमः, ॐ पूषणे नमः, ॐ भानवे नमः, ॐ अर्काय नमः, ॐ खगाय नमः, ॐ हिरण्यगर्भाय नमः, ॐ मरीचये नमः, ॐ आदित्याय नमः। ॐ श्री सवितृसूर्यनारायणाय नमः। ॐ आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने आयुः प्रज्ञाबलं वीर्यं तेजस्तेषां च जायते। अकालमृत्युहरणं सर्वव्याधिविनाशनं सूर्यपादोदकं तीर्थं जठरे धारयाम्यहम्। ॐ सूर्याय नमः। यानि कानि च पापानि जन्मान्तरकृतानि चातानि सर्वाणि नश्यन्तु प्रदक्षिणां पदे पदे। सूर्यदेवाय नमः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्।